भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य प्रथमः पाठः। प्रथमः अकारान्तः पुल्लिङ्गः प्रथमशब्दः प्रथमाविभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमाविभक्तिः एकवचनं। प्रथमः विशेषणं पाठः विशेष्यः। पहला पाठ। संघे शक्तिः कलौ युगे। संघे अकारान्तः पुल्लिङ्गः संघशब्दः सप्तमी विभक्तिः एकवचनं। शक्तिः इकारान्तः स्त्रीलिङ्गः शक्तिशब्दः प्रथमाविभक्तिः एकवचनं। कलौ इकारान्तः पुल्लिङ्गः कलिशब्दः सप्तमी विभक्तिः एकवचनं। युगे अकारान्तः पुल्लिङ्गः युगशब्दः सप्तमी विभक्तिः एकवचनं। कलौ विशेषणं युगे विशेष्यः। कलियुग में संघ में शक्ति है। पुरा किल कस्मिंश्चित् आश्रमे अवसत् कोऽपि महर्षिः। पुरा अव्ययः किल अव्ययः कस्मिंश्चित् अव्ययः आश्रमे अकारान्तः पुल्लिङ्गः आश्रमशब्दः सप्तमी विभक्तिः एकवचनम्। अवसत् वसनिवासे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कः सर्वनामपुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः महर्षिः इकारान्तः पुल्लिङ्गः महर्षिशब्दः प्रथमा विभक्तिः एकवचनं। कस्मिंश्चित् विशेषणम् आश्रमे विशेष्यः। कः विशेषणं महर्षिः विशेष्यः। आसमन्तात् श्राम्यन्ते अत्र इति आश्रमः तस्मिन् आश्रमे। महाश्चासौ ऋषिश्च महर्षिः। प्राचीन काल में किसी आश्रम में कोई महर्षि रहा। सो अतीव चतुरो बहुश्रुतश्चासीत्। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। अतीव अव्ययः चतुरः अकारान्तः पुल्लिङ्गः चतुरशब्दः प्रथमा विभक्तिः एकवचनं। बहुश्रुतः अकारान्तः पुल्लिङ्गः बहुश्रुतशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। बहूनि श्रुतानि शास्त्राणि यस्य सः बहुश्रुतः। वह बहुत ही चतुर और बहुत शास्त्रों को सुना हुआ था। कुशलोऽयम् अध्यापकः इति तस्मिन् जनपदे सोऽभवत् सर्वेषां पूजास्थानं। कुशलः अकारान्तः पुल्लिङ्गः कुशलशब्दः प्रथमा विभक्तिः एकवचनम्। अयं सर्वनामपुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। अध्यापकः अकारान्तः पुल्लिङ्गः अध्यापकशब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः तस्मिन् सर्वनामपुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं। जनपदे अकारान्तः पुल्लिङ्गः जनपदशब्दः सप्तमी विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सर्वेषां सर्वनामपुल्लिङ्ग सर्वशब्दः षष्ठी विभक्तिः बहुवचनं। पूजास्थानम् अकारान्तः नपुंसकलिङ्ग पूजास्थानशब्दः प्रथमा विभक्तिः एकवचनं। कुशलः अयं विशेषणे अध्यापकः विशेष्यः। तस्मिन् विशेषणं जनपदे विशेष्यः। अध्यापयति इति अध्यापकः। पूजायाः स्थानं पूजास्थानं। यह अध्यापक कुशल है ऐसा उस जनपद में वह सभी का पूजा स्थान हुआ। गच्छता कालेन स मुनिर्वृद्धत्वमापन्नः। गच्छता तकारान्तः पुल्लिङ्गः गच्छत् शब्दः तृतीया विभक्तिः एकवचनं। कालेन अकारान्तः पुल्लिङ्गः कालशब्दः तृतीया विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। मुनिः इकारान्तः पुल्लिङ्गः मुनिशब्दः प्रथमा विभक्तिः एकवचनं। वृद्धत्वम् अकारान्तः नपुंसकलिङ्ग वृद्धत्वशब्दः द्वितीया विभक्तिः एकवचनम्। आपन्नः अकारान्तः पुल्लिङ्गः आपन्नशब्दः प्रथमा विभक्तिः एकवचनं। गच्छता विशेषणं कालेन विशेष्यः। सः विशेषणं मुनिः विशेष्यः। कुछ समय के बाद वह मुनि वृद्धत्व को प्राप्त हुआ। वृद्धस्य भावः वृद्धत्वं तत् वृद्धत्वं। ततः एकस्मिन् दिने स्वनिधनकालम् आसन्नं ज्ञात्वा सः आत्मनस्तनयान् समाहूय अवदत्। ततः अव्ययः एकस्मिन्
सर्वनाम नपुंसकलिंग एकशब्दः सप्तमी विभक्तिः एकवचनं दिने। अकारान्तः नपुंसकलिंग दिनशब्दः सप्तमी विभक्तिः एकवचनं स्वनिधनकालम्। अकारान्तः पुल्लिङ्गः स्वनिधनकालशब्दः द्वितीया विभक्तिः एकवचनम् आसन्नम्। अकारान्तः पुल्लिङ्गः आसन्नशब्दः द्वितीया विभक्तिः एकवचनं ज्ञात्वा अव्ययः सः। सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम् आत्मनः। नकारान्तः पुल्लिङ्गः आत्मन् शब्दः षष्ठी विभक्तिः एकवचनं तनयान्। अकारान्तः पुल्लिङ्गः तनयशब्दः द्वितीया विभक्तिः बहुवचनं समाहूय अव्ययः अवदत्। वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। एकस्मिन् विशेषणं दिने विशेष्यः। आसन्नं विशेषणं स्वनिधनकालं विशेष्यः। स्वस्य निधनं स्वनिधनं। स्वनिधनस्य कालः स्वनिधनकालः। तं स्वनिधनकालम्। उसके बाद एक दिन अपने निधन समय को पास जानकर वह अपने पुत्रों को बुलाकर बोला, अयि बालकाः प्रस्थितोऽहम् अस्मान् मृत्युलोकात् देवलोकम्। अयि अव्ययः बालकाः। अकारान्तः पुल्लिङ्गः बालकशब्दः संबोधन प्रथमा विभक्तिः बहुवचनं। प्रस्थितः अकारान्तः पुल्लिङ्गः प्रस्थितशब्दः प्रथमा विभक्तिः एकवचनम्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अस्मात्। सर्वनाम पुल्लिङ्ग इदं शब्दः पंचमी विभक्तिः एकवचनं मृत्युलोकात्। अकारान्तः पुल्लिङ्गः मृत्युलोकशब्दः पंचमी विभक्तिः एकवचनं देवलोकम्। अकारान्तः पुल्लिङ्गः देवलोकशब्दः द्वितीया विभक्तिः एकवचनम्। अस्मात् विशेषणं मृत्युलोकात् विशेष्यः। हे बच्चों, मैं इस मृत्युलोक से देवलोक की ओर प्रस्थान कर रहा हूँ। मृत्योः लोकः मृत्युलोकः तस्मात् मृत्युलोकात्। देवानां लोकः देवलोकः तं देवलोकम्। न केनापि शोचनीयं मे मरणं। न अव्ययः केन। सर्वनाम पुल्लिङ्ग किं शब्दः तृतीया विभक्तिः एकवचनम् अपि अव्ययः शोचनीयम्। अकारान्तः नपुंसकलिङ्ग शोचनीय शब्दः प्रथमा विभक्तिः एकवचनं मे। सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं मरणम्। अकारान्तः नपुंसकलिङ्ग मरणशब्दः प्रथमा विभक्तिः एकवचनम्। शोचनीयं विशेषणं मरणं विशेष्यः। शोचितुं योग्यं शोचनीयं। किसी के द्वारा भी मेरी मृत्यु शोक नहीं किया जाना चाहिए। ईश कृपया सुखेनेव तनुमेतां त्यक्तुं समर्थोऽस्मि। ईश कृपया आकारान्तः स्त्रीलिङ्गः ईश कृपा शब्दः तृतीया विभक्तिः एकवचनं सुखेन। अकारान्तः नपुंसकलिङ्ग सुखशब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः तनुम्। उकारान्तः स्त्रीलिङ्गः तनुशब्दः द्वितीया विभक्तिः एकवचनम् एतां। सर्वनाम स्त्रीलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं त्यक्तुम् अव्ययः समर्थः। अकारान्तः पुल्लिङ्गः समर्थशब्दः प्रथमा विभक्तिः एकवचनम् अस्मि। असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनम्। एतां विशेषणं तनुं विशेष्यः। ईशस्य कृपा ईशकृपा तया ईशकृपया। ईश्वर की कृपा से इस शरीर को सुखपूर्वक ही छोड़ने को समर्थ हूँ। युष्माभिः पुनः अस्मिन् आश्रमपदे सद्धर्मेण व्यवहर्तव्यम्। युष्माभिः सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः बहुवचनं पुनः अव्ययः अस्मिन्। सर्वनाम नपुंसकलिङ्ग इदं शब्दः सप्तमी विभक्तिः एकवचनम् आश्रमपदे। अकारान्तः नपुंसकलिङ्ग आश्रमपदशब्दः सप्तमी विभक्तिः एकवचनं सद्धर्मेण। अकारान्तः पुल्लिङ्गः सद्धर्मशब्दः तृतीया विभक्तिः एकवचनं व्यवहर्तव्यम्। अकारान्तः नपुंसकलिङ्ग व्यवहर्तव्यशब्दः प्रथमा विभक्तिः एकवचनम्। अस्मिन् विशेषणम् आश्रमपदे विशेष्यः।
सच्चासो धर्मश्च सद्धर्मः तेन सद्धर्मेण। आश्रमस्य पदम आश्रमपदम तस्मिन् आश्रमपदे। फिर तुम्हारे द्वारा इस आश्रम के स्थान में सद्धर्म से व्यवहार किया जाना चाहिए। न कदापि मतिभेदो जायतां मम पुत्रेषु युष्मासु। न अव्ययः कदा अव्ययः अपि अव्ययः मतिभेदः। अकारान्तः पुल्लिङ्गः मतिभेदशब्दः प्रथमा विभक्तिः एकवचनं। जायतां जनि प्रादुर्भावे धातुः लोट्लकार प्रथमपुरुषः एकवचनं। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। पुत्रेषु अकारान्तः पुल्लिङ्गः पुत्रशब्दः सप्तमी विभक्तिः बहुवचनं। युष्मासु सर्वनाम युष्मत् शब्दः सप्तमी विभक्तिः बहुवचनं। मतेः भेदः मतिभेदः। मेरे तुम पुत्रों में कभी मतभेद उत्पन्न न हो। उक्तम ही उक्तम अकारान्तः नपुंसकलिंग उक्त शब्दः प्रथमा विभक्ति एकवचनं। ही अव्ययः। कहा भी गया है। संहतिः श्रेयसी पुंसां विगुणेष्वपि बन्धुषु तुषैरपि परित्यक्ता न प्ररोहन्ति तण्डुलाः। संहतिः इकारान्तः स्त्रीलिङ्गः संहति शब्दः प्रथमा विभक्तिः एकवचनं। श्रेयसी ईकारान्तः स्त्रीलिङ्गः श्रेयसी शब्दः प्रथमा विभक्तिः एकवचनं। पुंसां सकारान्तः पुल्लिङ्गः पुंसु शब्दः षष्ठी विभक्तिः बहुवचनं। विगुणेषु अकारान्तः पुल्लिङ्गः विगुणशब्दः सप्तमी विभक्तिः बहुवचनम्। अपि अव्ययः बन्धुषु उकारान्तः पुल्लिङ्गः बन्धुशब्दः सप्तमी विभक्तिः बहुवचनं। तुषैः अकारान्तः पुल्लिङ्गः तुषशब्दः तृतीया विभक्तिः बहुवचनम्। अपि अव्ययः परित्यक्ताः अकारान्तः पुल्लिङ्गः परित्यक्तशब्दः प्रथमा विभक्तिः बहुवचनं। न अव्ययः प्ररोहन्ति प्रपूर्वक रुहबीज जन्मनि प्रादुर्भावे च धातुः रुहबीज जन्मनि प्रादुर्भावे च धातुः लट्लकार प्रथमपुरुषः बहुवचनं। तण्डुलाः अकारान्तः पुल्लिङ्गः तण्डुलशब्दः प्रथमा विभक्तिः बहुवचनं। संहतिः विशेषणं श्रेयसी विशेष्यः। विगुणेषु विशेषणं बन्धुषु विशेष्यः। परित्यक्ताः विशेषणं तण्डुलाः विशेष्यः। विगतः गुणः यस्मात् सः विगुणः तेषु विगुणेषु। बंधुओं के गुणहीन होने पर भी पुरुषों के लिए संगठन श्रेष्ठ होता है। जैसे भूसी अलग किए जाने पर चावल नहीं उगते हैं। अपरं च संहति कार्य साधिका इति संप्रत्येव दर्शयामि। अपरम अव्ययः च अव्ययः संहतिः इकारान्तः स्त्रीलिङ्गः संहति शब्दः प्रथमा विभक्तिः एकवचनं। कार्यसाधिका आकारान्तः स्त्रीलिङ्गः कार्यसाधिका शब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः सम्प्रति अव्ययः एव अव्ययः दर्शयामि। दर्शि धातुः लट्लकार उत्तमपुरुषः एकवचनं। कार्यस्य साधिका कार्यसाधिका। और भी संगठन कार्य को सिद्ध करने वाली होती है, ऐसा अभी दिखाता हूँ। इत्युक्त्वा सह महर्षिः प्रादिशत् पुत्रान् काष्ठभारम् आहर्तुम्। इति अव्ययः उक्त्वा अव्ययः सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। महर्षिः इकारान्तः पुल्लिङ्गः महर्षि शब्दः प्रथमा विभक्तिः एकवचनं। प्रादिशत् प्रपूर्वक दिश अतिसर्जने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। पुत्रान् अकारान्तः पुल्लिङ्गः पुत्रशब्दः द्वितीया विभक्तिः बहुवचनं। काष्ठभारम् अकारान्तः पुल्लिङ्गः काष्ठभारशब्दः द्वितीया विभक्तिः एकवचनम्। आहर्तुम् अव्ययः सः विशेषणं महर्षिः विशेष्यः। काष्ठानां भारः काष्ठभारः तं काष्ठभारम्।
ऐसा कहकर वह महर्षि पुत्रों को लकड़ी के भार को लाने के लिए आदेश दिया। तैस्तथानुष्ठिते सति सोभाषत। तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं तथा अव्ययः अनुष्ठिते। अकारान्तः पुल्लिङ्गः अनुष्ठितशब्दः सप्तमे विभक्तिः एकवचनं सति। तकारान्तः पुल्लिङ्गः सत् शब्दः सप्तमे विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम् अभाषत। भाषव्यक्तायां वाचे धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। उनके द्वारा वैसे किए जाने पर उसने बोला, अयि बालाः एनं काष्ठभारं खण्डयत यूयम् एकैकश इति। अयि अव्ययः बालाः अकारान्तः पुल्लिङ्गः बालशब्दः संबोधन प्रथमा विभक्तिः बहुवचनम्। एनं सर्वनाम पुल्लिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। काष्ठभारम् अकारान्तः पुल्लिङ्गः काष्ठभारशब्दः द्वितीया विभक्तिः एकवचनं। खण्डयत खडिभेदने धातुः लोट्लकार मध्यमपुरुषः एकवचनं। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। एकैकशः अव्ययः इति अव्ययः। एनं विशेषणं काष्ठभारं विशेष्यः। हे बच्चों, तुम सब इस काष्ठभार को एक एक करके तोड़ो। तदनुसारेण तैस्त्रिभिः पुत्रैः तस्य भञ्जने प्रयत्नाः कृताः। तदनुसारेण अकारान्तः पुल्लिङ्गः तदनुसारशब्दः तृतीया विभक्तिः एकवचनं। तैः सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः बहुवचनं। त्रिभिः संख्यावाची पुल्लिङ्ग त्रिशब्दः तृतीया विभक्तिः बहुवचनं। पुत्रैः अकारान्तः पुल्लिङ्गः पुत्रशब्दः तृतीया विभक्तिः बहुवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। भञ्जने अकारान्तः नपुंसकलिङ्ग भञ्जनशब्दः सप्तमी विभक्तिः एकवचनं। प्रयत्नाः अकारान्तः पुल्लिङ्गः प्रयत्नशब्दः प्रथमा विभक्तिः बहुवचनं। कृताः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः बहुवचनं। तैः त्रिभिः विशेषणे पुत्रैः विशेष्यः। उसके अनुसार उन तीनों पुत्रों के द्वारा उसको तोड़ने में बहुत सारे प्रयत्न किए गए, किंतु नैकोपि समर्थो भवत् तम खण्डयितुं। किंतु अव्ययः न अव्ययः एकः सर्वनाम पुल्लिङ्ग एकशब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः। समर्थः अकारान्तः पुल्लिङ्गः समर्थशब्दः प्रथमा विभक्तिः एकवचनम् अभवत्। भूसत्तायां धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। खण्डयितुम् अव्ययः। किंतु उसको तोड़ने में कोई भी समर्थ नहीं हुआ। ततो भारादुन्मोचितानि काष्ठानि भङ्क्तुं तान् आज्ञापयत् सः वृद्धः। ततः अव्ययः भारात् अकारान्तः पुल्लिङ्गः भारशब्दः पंचमे विभक्तिः एकवचनं। उन्मोचितानि अकारान्तः नपुंसकलिङ्ग उन्मोचितशब्दः द्वितीया विभक्तिः बहुवचनं। काष्ठानि अकारान्तः नपुंसकलिङ्ग काष्ठशब्दः द्वितीया विभक्तिः बहुवचनं। भङ्क्तुम् अव्ययः। तान् सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः बहुवचनं। आज्ञापयत् आङ्पूर्वक ज्ञापि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। वृद्धः अकारान्तः पुल्लिङ्गः वृद्धशब्दः प्रथमा विभक्तिः एकवचनं। भाराद् उन्मोचितानि विशेषणं काष्ठानि विशेष्यः। सः विशेषणं वृद्धः विशेष्यः। उसके बाद भार से खोले हुए लकड़ियों को तोड़ने के लिए वह वृद्ध उनको आज्ञा दिया। तदनुरोधात् तानि सर्वाण्यपि काष्ठानि पृथक् पृथक् लीलयेव भग्नानि तैः पुत्रैः।
तदनुरोधात् अकारान्तः पुल्लिङ्गः तदनुरोधशब्दः पञ्चमी विभक्तिः एकवचनं। तानि सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। सर्वाणि सर्वनाम नपुंसकलिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनम्। अपि अव्ययः। काष्ठानि अकारान्तः नपुंसकलिङ्ग काष्ठशब्दः प्रथमा विभक्तिः बहुवचनं। पृथक् अव्ययः पृथक् अव्ययः। लीलया आकारान्तः स्त्रीलिङ्गः लीलाशब्दः तृतीया विभक्तिः एकवचनम्। एव अव्ययः। भग्नानि अकारान्तः नपुंसकलिङ्ग भग्नशब्दः प्रथमा विभक्तिः बहुवचनं। तैः सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः बहुवचनं। पुत्रैः अकारान्तः पुल्लिङ्गः पुत्रशब्दः तृतीया विभक्तिः बहुवचनं। तानि सर्वाणि विशेषणे काष्ठानि विशेष्यः। तैः विशेषणं पुत्रैः विशेष्यः। तस्य अनुरोधः तदनुरोधः तस्मात् तदनुरोधात्। उसके अनुरोध से वे सारी लकड़ियाँ अलग अलग सरलता से ही उन पुत्रों के द्वारा तोड़ दिए गए। एतदालोक्य असौ मुनिः प्राह। एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनम्। आलोक्य अव्ययः। असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। मुनिः इकारान्तः पुल्लिङ्गः मुनिशब्दः प्रथमा विभक्तिः एकवचनं। प्राह प्रपूर्वक ब्रूञ व्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनम्। इसको देखकर वह मुनि बोला, पश्यत एनं संहत्याः प्रभावम्। पश्यत दृशिर् प्रेक्षणे धातुः लोट् लकार मध्यमपुरुषः बहुवचनम्। एनं सर्वनाम पुल्लिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। संहत्याः इकारान्तः स्त्रीलिङ्गः संहति शब्दः षष्ठी विभक्तिः एकवचनं। प्रभावम् अकारान्तः पुल्लिङ्गः प्रभावशब्दः द्वितीया विभक्तिः एकवचनम्। एनं विशेषणं प्रभावं विशेष्यः। देखो इस संगठन के प्रभाव को। तथैव यावद् यूयं संहता तावन्न कोऽपि शत्रुः युष्माकं विनाशाय अलम्। तथा अव्ययः एव अव्ययः। यावत् अव्ययः। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। संहताः अकारान्तः पुल्लिङ्गः संहत शब्दः प्रथमा विभक्तिः बहुवचनं। तावत् अव्ययः न अव्ययः। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। शत्रुः उकारान्तः पुल्लिङ्गः शत्रुशब्दः प्रथमा विभक्तिः एकवचनं। युष्माकं सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः बहुवचनं। विनाशाय अकारान्तः पुल्लिङ्गः विनाशशब्दः चतुर्थी विभक्तिः एकवचनम्। अलम् अव्ययः। वैसे ही जब तक तुम सब संगठित हो तब तक कोई भी शत्रु तुम्हारे विनाश के लिए पर्याप्त नहीं। परम व्यस्ताश्चेद्यूयं हेलयेव विनश्येत। परम अव्ययः। व्यस्ताः अकारान्तः पुल्लिङ्गः व्यस्तशब्दः प्रथमा विभक्तिः बहुवचनं। चेत् अव्ययः। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। हेलया आकारान्तः स्त्रीलिङ्गः हेला शब्दः तृतीया विभक्तिः एकवचनम्। एव अव्ययः। विनश्येत विपूर्वक णश अदर्शने धातुः विधिलिङ्ग लकार प्रथमपुरुषः एकवचनम्। पर बिखरे हुए तुम सब सरलता से ही नष्ट कर दिए जाने चाहिए। अतएव उपरिनिर्दिष्टं कविवचनं मनसि निधाय सर्वथा व्यवहर्तव्यं तदनुरोधेन इति उपदिश्य पंचत्वं गतः सः महर्षिः। अतः अव्ययः एव अव्ययः। उपरि अव्ययः। निर्दिष्टम् उपरि निर्दिष्टम् अकारान्तः नपुंसकलिङ्ग उपरि निर्दिष्टशब्दः द्वितीया विभक्तिः एकवचनं। कविवचनम् अकारान्तः नपुंसकलिङ्ग कविवचनशब्दः द्वितीया विभक्तिः एकवचनं। मनसि सकारान्तः नपुंसकलिङ्ग मनस् शब्दः सप्तमी विभक्तिः एकवचनं।
निधाय अव्ययः सर्वथा अव्ययः व्यवहर्तव्यम्। अकारान्तः नपुंसकलिङ्गः व्यवहर्तव्य शब्दः प्रथमा विभक्तिः एकवचनं। तदनुरोधेन अकारान्तः पुल्लिङ्गः तदनुरोधशब्दः तृतीया विभक्तिः एकवचनम्। इति अव्ययः उपदिश्य अव्ययः पञ्चत्वम्। अकारान्तः नपुंसकलिङ्गः पञ्चत्वशब्दः द्वितीया विभक्तिः एकवचनं। गतः अकारान्तः पुल्लिङ्गः गतशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं। महर्षिः इकारान्तः पुल्लिङ्गः महर्षिशब्दः प्रथमा विभक्तिः एकवचनं। निर्दिष्टं विशेषणं कविवचनं विशेष्यः। सः विशेषणं महर्षिः विशेष्यः। इसीलिए ही ऊपर कहे हुए कविवचन को मन में धारण करके सब प्रकार से व्यवहार करना चाहिए। ऐसा उपदेश करके वह महर्षि पंचत्व को प्राप्त हुआ। इति प्रथमः पाठः।